नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मा चतुर्ग्रह योगानां निरूपणं स्वस्य सारावल्याम् इत्थं प्रकटयति। मुखरसुभगप्राज्ञो दृढसौख्यसत्त्वशौचसम्पन्नः धीरो मित्रसहायो रविबुधसितसौरिसंयोगे। आदौ भवन्तः श्लोकः शृण्वन्तु। अथ अस्य श्लोकस्य सारांशः। एष योगे जातः नरः कीदृशः भवति, अस्य योगस्य प्राधान्यः वा अस्ति न वा इत्येव श्लोकेन अस्माद् आचार्यः विशदीकरोति। अतः अस्मिन् श्लोके जातः नरः मुखरः भवति। अत्र मुखरः इत्यस्य सः शब्दायमानः भवति। सः समये असमये अपि स्वस्य वाग्घोषणं करोति इत्यर्थः। ईदृशः जनः भवति मुखरी, शब्दायमानः इत्यर्थः। पुनः सः नरः सुभगः भवति, सः सौभाग्ययुक्तः भवति। पुनः प्राज्ञः भवति, प्रज्ञा अस्य अस्ति इति प्राज्ञः, सः प्रज्ञावान् भवति, सः बुद्धिमान् भवति इत्यर्थः। पुनः सः दृढसौख्यः भवति। दृढं सौख्यं यस्य सः दृढसौख्यः, अस्य दृढसुहृदः अस्य लभते इत्यर्थः। दृढसौख्यः सः भवति। पुनः सः सम्पन्नः भवति, सः धनिकः भवति इत्यर्थः। पुनः सः सत्त्वः भवति, सः पराक्रमशाली भवति। अस्य सत्त्वगुणमस्ति, अतः सः पराक्रमी भवति इत्यर्थः। पुनः सः शुची भवति, सः शुचित्वेन वर्तते इत्यर्थः। अत्र समस्तपदरूपेणस्य व्याख्यानं कर्तुं शक्यते। सः सत्त्वशौचसम्पन्नः भवति, सः सत्त्वशौचाभ्यां सम्पन्नः भवति। अत्र सः पराक्रमेण शुचित्वेन च सम्पन्नः भवति इत्यर्थः। एषः योगः सुयोगः भवति। योगस्मिन् आचार्यः समीचीनफलमेव विशदीकरोति। धन्यवादः।